ओं श्री हरये नमः। अथ श्रीमन्नारायणीये पञ्चमदशकं विराट्पुरुष उत्पत्तिः प्रकारवर्णनम्। व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभूत् नान्नो न रात्रे स्थितिः तत्रैकस्त्वमसिष्यताः किल परानन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च द्विपरार्धकालविगतौ ईक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहायक्रियाम् मायासन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधताम् आसाद्य वैकारिकः भूयस्तैजसतामसाविति भवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्धि अहङ्कृतिमिळच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोऽथ च सरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आद्याध्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणाः देवाश्च जाताः पृथक् नोषेकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयं साहस्रैः
करपादमूर्धनिवहैः निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात्। ॐ श्रीहरये नमः। अथ श्रीमन्नारायणीये पञ्चमदशकं समाप्तम्।